श्री महालक्ष्मीकृतगणपती स्तोत्र गणपती स्तोत्राने आयुष्यातील दुःख दारिद्र्य क्लेश भय, चिंता, दूर होऊन आयुष्यात धनसंपत्ती ऐश्वर निर्विघ्नता संपन्नता आरोग्य आरोग्यसंपन्न दीर्घायुष्याची प्राप्ती होते नमो महाधराय नानालीधराय ते सदा स्वानन्दसंस्थाय भक्तिगम्याय वै नमः अनन्तानन्ददेहाय ह्यनन्तविभवायते अनन्तहस्तपादाय सदानन्दाय वै नमः चराचरमयायैव चराचर विवर्जित योगशान्ति प्रदात्रेते सदा योगस्वरूपिणे अनादये गणेशादिमध्यान्तस्वरूपिणे आदिमध्यान्तहीनाय विघ्नेशाय नमो नमः सर्वादिपूजकायव सर्वपूजाय ते नमः सर्वेषां कारणा एव ज्येष्ठराजाय ते नमः विनायकाय सर्वेषां नायकाय विशेषता धुण्डिराजाय हेरम्ब भक्तेशाय नमो नमः सृष्टिकर्त्रे सृष्टिहर्ते पालकाय नमो नमः त्रिविर्हीनाय देवेश गुणेशाय नमो नमः कर्मणां फलदात्रे च कर्मणां चालकाय ते कर्माकर्मादिहीनाय लम्बोदर नमोऽस्तु ते योगेशाय च योगिभ्यो योगदाय गजानन सदा शान्तिघना एव ब्रह्मभूताय ते नमः किं स्तौमि गणनाथं त्वां सतां ब्रह्मपतिं प्रभो अथश्च प्रणमामि त्वां तेन तुष्टो भव प्रभो धन्याहं कृतकृत्याहं क्रुत सफलो मे भवो भवत धन्यो मे जनकौनाथ यया दृष्टो गजानना एवं स्तुतवती सा तं भक्तियुक्तेन चेतसा शाश्रुयुक्ता बभूवात् बाष्पकण्ठा युधिष्ठरा तामुवाच गणाधीशो वरं वृणो यथेप्सितं दास्यामि ते महालक्ष्मि भक्तिभावेन तोषिता त्वया कृतं च मे स्तोत्रं भुक्तिमुक्तिप्रदं भवेत् पठतां शृण्वतां देवी नानाकार्यकरं तथा धनधान्यादिशम्भुदं सुखं विन्दति मानवा श्री महालक्ष्मी गणपतिस्त संपूर्ण जय श्री गणेश महालक्ष्मी विजयते